ओम नमोस्तु रामाय च लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्र यमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओम शशितरामचन्द्राभ्यां नमः। चतुश्चत्वारिंशः सर्गः। सन्धिष्टोडाक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बूमाली महादंष्ट्रो निर्जगाम धनुर्धर रक्तमाल्याम्बरधर स्रग्वीरुचिरकुण्डल महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुशक्र धनुप्रक्षं महदरुचिरसायकं विस्फारयानो वेगेन भद्रासनि शमस्वनं तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्चव नभश्चैव सहसा समपूर्यत रथेन खरयुक्तेन तमागतमुदीक्ष्य स हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तं तोडन् विटङ्कस्थं हनुमन्तं महाकपिं जम्बूमाली महातेजा विव्याधनिस्तैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णेन बाहुर्विव्याधनाराचेर्दस्भिस्तु कपीश्वरं तस्य तच्छुचुवे ताम्रं सरेणाभिहतं मुखं शरदीबाम्बुजं फुल्लं विद्धं भास्कररश्मिना तत्तस्य रक्तं रक्तेन रञ्जितं सुशुभे मुखं यथाकाशी महापद्मं सिक्तं काञ्चनबिन्दुभे चुकोपबाणाभिहतो राक्षसस्य महाकपि तथा पार्श्वे विपुलां ददर्श महतीं शिलां तरसा तां समुत्पाट्य चिक्षेप जववद्बली तां शरेर्दस्भे क्रुद्धस्ताडयामास राक्षस विपन्नं कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्राम्यामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेप सुबहुन्बाणान् जम्बूमाली महाबलः सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तु स्तनान्तरे सौसरे पूरितनु क्रोधेन महतावृतः तमेव परिघं गृह्य भ्राम्यामास वेगितः तिवेगेन भ्रामयित्वा बलोत्कटः परिघं पातयामास जम्बूमालेर्महोडसि तस्य चैव शिरो नास्ति न बाहु जानुनी न च न धनुर्न रथो नाश्वास्तत्रा दृश्यन्तने सवा सहतस्तरसा तेन जम्बूमाली महारथः पपातनिहितो भूमो चूर्णितां विबद्ध्रुमः जम्बूमालिं सुनिहितं किङ्करांस महाबलान् चुक्रोधरावनः श्रुत्वा क्रोधसंरक्तलोचनः सरोस्संवर्तिताम्रलोचनः प्रहस्तपुत्रे निहिते महाबले अमात्यपुत्रानतिविर्ज विक्रमान् समाधिदेशासु निशाचरेश्वरः इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे चतुश्चत्वारिंशः सर्गः श्री सीतारामचन्द्रार्पणमस्तु अथ पंचचत्वारिंशः सर्गः ततस्ते राक्षसेन्द्रेण चोदिता मंत्रिणः सुता निर्ययुर्भवना तस्मात् सप्तसप्तार्चिवर्चसः महद्बलपरिवारा धनुष्मन्तो महाबला कृतास्त्रास्त्रविदां श्रेष्ठा परस्पर जयेशिना हेमजाल परिक्षिप्ते ध्वजवद्भिः पताकिभिः तोयदस्वन निर्घोषैर्बाजीयुक्तैर्महारथे तप्तकाञ्चन चित्राणि चापान्यमित विक्रमा विस्फारयन्तः संघृष्टा तदिवन्तैवाम्बुधा जनन्यस्ता सतस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ता स्वबान्धव सुहृज्जनाः ते परस्पर संघर्षात् तप्त कांचन भूषणा अभिपेतुर्हनुमन्तं तोरणस्थमवस्थितं श्रीकान्तो बाणदृष्टिं ते रथगर्जित निष्वणा प्राविट्कालिवां भोदा वीरेचूर्णैरिताम्बुधाः अवकीर्णस्ततस्ताभिर्हनुमान् शरवृष्टिभिः अभवत् संवृताकारः शैलडाडिववृष्टिभिः स्वशरान् वञ्चयामास तेषाम् आशुचरः कपिरथवेगान् सवीराणां विचरन् विमलेऽम्बरे स तैः क्रीडन् धनुष्मद्भिर्व्योम्नि वीरः प्रकाशते धनुष्मद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे स कृत्वा निर्णदं घोडं त्रासयंस्तां महाचमुं चकार हनुमान वेगम तेषु रक्षसु वीर्यवान् तले नाभिहनत् कांसित् पादे कांसित् परन्तपा मुष्टिभिश्चा हनत् कांसित् नखै कांसित् व्यदारयत् प्रममाथोरसा कांसित् दूरोभ्याम् अपरानपि केचित् तस्यैव नादेन तत्रैव पतिता भुवि ततस्ते स्वपन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत् सर्वं दिशो दशभयार्दितं विनेदुर्विश्वरं नागा निपेतुर्भुवि सुवाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णा भवद्रथैः स्रवता रुधिरेणाथ स्रवन्त्यो दर्शिताः पथि विविधैश्च स्वनिर्लङ्का नडाद् विकृतं तदा स तान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपियुत्सुरन्ये पुनरेव राक्षसैस्तदेव वीरोऽभिजगाम तोरणम् इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे पंचचत्वारिंशः सर्गः श्री सीतारामचन्द्रार्पणमस्तु अथ षट्चत्वारिंशः सर्गः हतान् सुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारः चकारमतिमुत्तमां स विरूपाक्षो दुर्धरं चैव राक्षसं प्रघशं भास्करणं च पंचसेनाग्रनायकान् सन्धिदेशरसग्रीवो वीरान्नय विशारदान् हनुमद्ग्रहणे व्यग्रां वायु वेग समान युधि यातसेनाग्रगाः सर्वे महाबल परिग्रहाः सबाजिरथमातंगा स्वकपि शास्यतामिति जत्तैश्च खलु भाव्यं स्यात् तमासाद्य बनालयं कर्म चापि समाधेयं देशकाला विरोधितं न हेयं तं कपिं मन्ये कर्मणा प्रतिकर्तयन्
सर्वथा तन्महद्भूतं महाबलपरिग्रहं वानरोऽयम् इति ज्ञात्वा नहि शुध्यति मे मनः नैवाहं तं कपिं मन्ये यथेयं प्रस्तुता कथा भवेदेन्द्रेण वा सृष्टमस्मदर्थं तपोबलात् स्वनागयक्षगन्धर्वदेवासुरमहर्षया युष्माभिः प्रहितैः सर्वैर्मया सह विनिर्जिताः तैरवश्यं विधातव्यं जलीकं किञ्चिदेव न तदेव नात्र सन्देहः प्रसह्य परिगृह्यतां यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गाः स कपिशास्यतामिति नावमन्यो भवद्भिश्च कपिर्धीरपराक्रमः दृष्टा हि हरिया पूर्वे मया विपुल विक्रमा बाली च स सुग्रीवो जाम्बांश्च महाबल नील सेनापतिश्चैव ये चान्ये द्विविदादय नैव तेषां गतिर्भीमा न तेजो न पराक्रम न मतिर्न बलोत्साहो न रूपपरिकल्पनं महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्थाय क्रियतामस्य निग्रहः कामं लोकाश्रयः चन्द्राः स्वसुरासुरमानवा भवतामग्रतः स्थातुं न पर्याप्ता रणाजिरे तथापि तु न यज्ञेन जयमाकाङ्क्षतारणे आत्मारक्षा प्रयत्नेन युद्धसिद्धिर्हि चञ्चला ते स्वामी वचनं सर्वे प्रतिगृह्य मौजसा समुत्पेतुर्महावेगा हुतास समतेजसा रथैश्च मत्तिर्नागैश्च वाजिभिश्च महाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैः सर्वैश्चोपहिता बलैः ततस्तु ददशुर्वीरादीप्यमानं महाकपिं रश्मिमन्तविबुध्यन्तं स्वतेजो रश्मिमालिनं तोरणस्थं महावेगं महासत्त्वं महाबलं महामतिं महोत्साहं महाकायं महाभुजं तं समीक्षेव ते सर्वे दिक्षु सर्वा स्वस्थिता तैस्ते प्रहरणे धीमेरभिपेतुस्ततस्ततः तस्य पंचायशास्तीक्ष्णा सीता पीतमुखा सराशिरस्य कुपलपत्राभा दुर्धरेण निपातिता स्वते पंचभिराविद्ध सरे शिरसि वानरः उत्पपात नदन व्योम्नि दिशो दश विनादयन् ततस्तु दुर्धरो वीरा सर्था सज्जकारमुख किरण सर सतेर्नेके रविपेदे महाबल स कपिर्वारयामास तं व्योम्नि सरवर्षिणं वृष्टिमन्तं पयोदान्ते पयोदमिव मारुतः अर्जमान सतस्तेन दुर्धरेण नीलात्मजः चकार निनदं भूयो व्यवर्धच्च वीर्यवां स दूरं ससोत्पत्त्या दुर्धरस्य रथे हरिनिपात महावेगो विद्युद्राशिगिरायुव ततः स मथिताष्टास्त्वं रथं भग्नाक्षकुवरं विहाय नियपतद् भूमो दुर्धरश्चक्तिजीवितः तं विरूपाक्षो दृष्ट्वा निपतितं भुवि तौ जातरोषो दुर्धर्खा उत्पेतुररिन्दमौ स्वताभ्यं शाश्वतकृत्य विष्ठितो विमलेम्बरे मुद्गराभ्यं महाबाहुर्वक्षस्य विहतः कपितयोर्वेगवतोर्वेगं निहत्य स महाबल निपपात पुनर्भूमौ सुपर्णैव वेगितः स्वशालवृक्षमासाद्य समुत्पाट्य च वानरः ता उभो राक्षसो वीरो जघान पवनात्मजः ततस्थांस्त्रेण हतान् ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः प्रहस्य प्रघसो बलि भास्कर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलं यशस्विनवस्थितो पट्टिसेन सिताग्रेण प्रघसः प्रत्यपोथयत् भास्कर्णश्च शूलेन राक्षसः कपिकुञ्जरं स्वताभ्यां वीक्षतेर्गातैरसृग्दिग्धतनुरुह अभवद्वानरः क्रुद्धो बालसूर्यसमप्रभा समुत्पाट्य शृङ्गं स मृगव्यालपादपं जघान हनुमान् वीरो राक्षसो कपिकुञ्जरः गिरिशृङ्ग सुरिस्पृष्टो स्थिलसस्तौ बभूवतु ततस्ते स्वसन्नेषु सेनापतिषु पञ्चसु बलं तदवशेषं तु नास्यामासु वानरः अश्वैरस्वान् गजैर्नागान् योधैर्योधान् रथैरथान् स कपिर्नास्यामास सहस्राक्षैवासुरान् हैर्नागैस्तुरङ्गैश्च भग्नाक्षैश्च महारथैः हतैश्च राक्षसैर्भूमिरुद्धमार्गासमं ततः कपिस्तान् धजनीपतिनडने निहत्य वीरान् सबलान् सवाहनां तथैव वीरः परिगृह्य तोरणं कृतक्षणः काल इव प्रजाक्षय इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे षट्चत्वारिंशः सर्गः श्री सीतारामचंद्रार्पणमस्तु वत्सप्तचत्वारिंशः सर्गः सेनापतिं पंचशतुप्रमापितान् हनुमता सानुचरान् सवाहनान् निशम्य राजा समृद्धतोन्मुखं कुमारमक्षं तस्मैक्षताक्षं सतस्य दृष्ट्यर्पणसंप्रचोदितः प्रतापवान् काञ्चन चित्रकारमुखः समुत्पपातात् सदस्युदीरितो दुजातिमुख्यैर्हविषेव पावकः ततो महान् बालदिवाकरप्रभं प्रदप्तजाम्बो नदजाल सन्ततं रथं समास्थाय ययौ सवीर्जवान् महाहरिं तं प्रतिनयदितर्षभः ततस्तपः संग्रह संचयार्जितं प्रतप्तजाम्बो नदजालचित्रितं पताकिनं रत्नविभूषितध्वजं मनोजवाष्टाश्वभरे सुयोजितं सुरासुराधृश्यमसङ्गचारिणं तटित्प्रभं व्योमचरं समाहितं शतूनमष्टासि निबद्धबन्धुरं यथाक्रमाभेषितशक्तितोमरं विराजमानं प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा दिवाकराभं रथमास्थितस्ततः स निर्जगामा मरतुल्यविक्रमा स पूरयन् खं च महिं च साचलं तुरङ्गमातङ्गमहारथस्वनैः बलैः समेते तोरणस्थितं समर्थमासीनमुपागमत्कपिं शतं समासाद्य हरिं हरिक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितं विस्मृतजातसम्भ्रमं समीक्षताक्षो बहुमानचक्षुषा सतस्य वेगं च कपिर्महात्मनः पराक्रमं चारिषु रावणात्मजः
विचारयन् स्वं च बलं महाबलो युगक्षये सूर्यदेवाभिवर्धत सजातमन्युः प्रसमीक्ष्य विक्रमं स्थिरः सञ्जति दुर्निवारणं समाहितात्मा हनुमन्तमाहवे प्रचोदयामास सितैः सरिस्त्रिभिः ततः कपिं तं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोचितम् अवैक्षताक्ष समुदीर्णमानसं सवानपाणि प्रगृहीतकार्मुकः स हेमनिष्काङ्गदचारुकुण्डलः समाससादासु पराक्रमः कपिं तयोर्बभूवा प्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः ररास भूमिर्न ततापभानुमान् बभूव न वायुः प्रचचाल चाचला कपे कुमारस्य च वीर्यसंयुगं ननाद च द्योरुदधिश्च चुक्षुवे सतस्य वीरासु मुखान् पतत्रेण सुवर्णपुङ्खान् सविशानिभोरगान् समाधिसंयोग विमोक्ष तत्त्वविच्छरान् तत्रेण कपिमूर्धन्यताड्य सतैसरेर्मूर्धनि समं निपातिते छरन्नसिग्दिग्धविवृत्तनेत्र नवोदितादित्यनिभासरान् सुमान् व्यराजतादित्य इवान् सुमालिका ततः प्लवङ्गाधिपमन्त्रिषत्तमः समीक्ष्य तं राजवरात्मजां रणे उदग्रचित्रायुधचित्रकारमुखं जहर्ष चापुर्यत चाह भुवनमुखः समन्दराग्रस्तैवान् सुमाली विवृद्धकोपो बलवीर्यसंवृतः कुमारमक्षं सबलं सवाहनं ददाह नेत्राग्निमरीचिभिस्तदा ततः सभानासनसक्रकारमुखः सरप्रवर्षो युधिराक्षसाम्बुधः सरान्मुमोचासु हरीश्वराचले बलाहको वृष्टिमिवाचलोत्तमे कपिस्ततस्तं रणचण्डविक्रमं प्रवृद्धतेजो बलवीर्यसायकं कुमारमक्षं प्रसमीक्ष्य संयुगे ननाद हर्षाद्घनतुल्यनिश्वना सबालभावाद्युधिवीर्यदर्पिता प्रवृद्धमन्युः क्षतजोपमेक्षणा समाससादा प्रतिमं रणे कपिं गजो महाकूपमिवावृतं तृणैः सतेन बाणैः प्रसभं निपातिते सकारणादं घननादनिश्वना समुत्सहेनासु नभः समारुजन् भुजोरुविक्षेपणघोरदर्शना तमुत्पतन्तं समभिद्रवद्बली सराक्षसानां प्रवरः प्रतापवान् रथिरथश्रेष्ठतरः किरणशरैः पयोधर किरणच्छरैः पयोधरः शैलमिवास्मवृष्टिभिः शताञ्छरांस्तस्य हरिर्विमोक्षयंश्चचार वीरः पतिवायुसेविते शरान्तरे मारुतवद् विनिष्पतन् मनोजवः सञ्जति भीमविक्रमः तमात्तवाणाशनमाह भुवनमुखं खमास्त्रिणं तं विविधैः सरोत्तमैः अवैक्षताक्षं बहुमानचक्षुषा जगामचिन्तां स च मारुतात्मजा ततः शरेर्भिन्नभुजान्तरः कपिकुमारवर्येण महात्मना नदन्महाभुजा कर्मविशेषतत्त्वविद् विचिन्तयामास रणेर्पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययं कर्म महान् महाबलः न चास्य सर्वाहवकर्मशालिना प्रमापने मे मतिरत्र जायते अयं महात्मा च महांस्य वीर्यतः समाहितश्चातिसहस्र संयुगे असंशयं कर्म गुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजिता पराक्रमोत्साह विवृद्धमानसः समीक्षते मां प्रमुखोग्रतस्थिता पराक्रमो यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रकारिणा न खल्वयं नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापनं यस्य ममाद्य रोचते न वर्धमानोऽग्निरुपेक्षितुं जमा इति प्रवेगं तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकार वेगं तु महाबलस्तदा मतिं च चक्रेस्य वधे तदानीं सतस्य तानष्टवरान् महाहयान् समाहितान् भारसान् विवर्तने जघान वीरः पतिवायुसेविते तलप्रहारे पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः सतस्य पिङ्गाधिपमन्त्रि निर्जिता सभग्ननीडः परिवृत्तकुवरा कपात भूमो हतवाजिरम्बरा शतं परित्यज्य महारथो रथं सकारमुखः खड्गधराखमुत्पतन् ततोभियोगाद् ऋषिरुग्रवीर्यवान् विहाय देहं मरुतामिवालयं कपिस्ततस्तं विचरन्तमम्बरे पतत्रिराजानिलसिद्धसेविते समेत्य तं मारुतवेगविक्रमः क्रमेण जग्राह सपादयोर्दृढं शतं समाविद्य सहस्रशः कपिर्महोडगं गृह्य इवाण्डजेश्वरः मुमोच वेगात् त्रितुल्यविक्रमो महीतले सञ्जति वानरोत्तमः सभग्नबाहुरुकटिपयोधरः छरन्न शृङ्निर्मथितास्ति लोचना संभिन्नसन्धि प्रविकीर्णबन्धनो हतक्षितो वायुसुतेन राक्षसा महाकपिर्भूमितले निपीड्यतं चकार रक्षोधिपतिर्महद्भयं महर्षिभिश्चक्रचरैः समागतैः समेत्य भूतैश्च सयक्षपन्नगैः सुरैश्च सेन्द्रैर्भिषजातविस्मैर्हते कुमारे स कपिर्निरीक्षतः निहत्य तं बद्रिसुतोपमं रणे कुमारमक्षं क्षतजोपमेक्षणं तदेव वीरोऽभिजगाम तोरणं कृतक्षणः कालैव प्रजाक्षये इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदि काव्ये सुन्दरकाण्डे 47 सर्गः। ओम श्री सीतारामचन्द्रार्पणमस्तु। ततस्तु रक्षोधिप अथ 48 सर्गः। ततस्तु रक्षो
ततस्तु रक्षोधिपतिर्महात्मा हनुमताक्षे नीते कुमारे मनः समाधाय सदेवकल्पं समादिदेशेन्द्रजितं सरोषा तमस्त्रविच्छस्त्रभितां वरिष्ठा सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु च दृष्टकर्मा पिता महाराधन संचितास्त्र तदस्त्रबलमासाद्य ससुरा समरुद्गणान् सेकु समरे स्थातुं सुरेश्वर समाश्रिता न कच्चित्सु लोकेषु संयुगेन गतश्रमा भूद्भिर्जाभिगुप्तस्य तपसा चाभिरक्षिता देशकालप्रधानश्च त्वमेव मतिशत्तमा न तेऽस्त्य शक्यं समरेषु कर्मणां न तेऽस्त्य कार्यं मतिपूर्वमन्त्रणेन स्वस्ति कश्चित् त्रिषु सङ्ग्रहेषु न वेदयस्तेऽस्त्रबलं बलं च ममानुरूपं तपसो बलं च ते पराक्रमशास्त्रबलं च संयुगेन त्वां समासाद्य रणावमर्दे मनः श्रमं गच्छति निश्चितार्थं निहिता किङ्करा सर्वे जम्बूमाली च राक्षसा अमात्यपुत्रा वीराश्च पञ्चसेनाग्रगामिना बलानि सुसमृद्धानि शाश्वनाग्रथानि च सहोदरस्ते दयिता कुमारोक्षश्च सुदिता न तु ते स्वेव मे सारो जस्पद्यदि सूदना इदं च दृष्टा निहितं महद्बलं कपे प्रभावं च पराक्रमं च त्वमात्मनश्चापि निरीक्ष्य सारं कुरुस्व वेगं स्वबलानुरूपं बलाभमर्दस्त्वयि सन्निकृष्टे यथा गते साम्यति शान्तशत्रौ तथा समीक्षात्मबलं परं च समारभस्वास्त्रभृतां वरिष्ठ न वीरसेनागणशस्त्यवन्ति न वज्रमादाय विशालसारं न मारुतस्यास्ति गतिप्रमाणं न चाग्निकल्पः कर्णेन हन्तुं तमेवमर्थं प्रसमीक्ष्य सम्यक् स्वकर्मसाम्याद्धि समाहितात्मा स्मरन् स दिव्यं धनुषस्य वीर्यं व्रजाक्षतं कर्म समारभस्व न खलीयं मतिश्रेष्ठा यत्त्वां प्रेषयाम्यहम् इयं च राजधर्माणां छत्रस्य च मतिर्मता नानाशस्त्रेषु सङ्ग्रामे वैसारथ्यमरिन्दम अवश्यमेव बोद्धव्यं काम्यस्य विजयोरणे तथा चतुस्तद्वचनं निशम्य प्रदक्षिणं दक्षसुतप्रभाव चकार भर्तारमतित्परेण रणाय वीरः प्रतिपन्नबुद्धिः ततस्ते स्वगणैरिष्टे जनेन्द्रजित् प्रतिपूजिता युद्धोदत्कृतोत्साह संग्रामं सम्प्रपद्यता श्रीमान् पद्मविशालाक्षो राक्षसाधिपते सुता निर्जगां महातीगा समुद्रैव पर्वणि स्वपक्षिराजोपमतुल्यवेगैर्व्याघ्रैश्चतुर्भैः सतु तीक्ष्णदंष्ट्रैरथं समायुक्तमसह्य वेगः समारूढोहेन्द्रजितेन्द्रकल्प सारथि धन्विनां श्रेष्ठः शस्त्रज्ञोऽस्त्रविदाम्बरा रथेनाव्ययो क्षिप्रं हनुमान् यत्र शोभवत् स तस्य रथनिर्घोषं व्यासनं कार्मुकस्य च निशम्य हरिवीरोऽसौ सम्प्रहृष्टतरो भवत् इन्द्रजित् चापमादाय शिवशल्यां ससायितो हनुमन्तमभिप्रेत्य जगामरन् पंडिता तस्मिन् तथा संजति जात हर्षे रणाय निर्गच्छति बाणपाणौ दिशश्च सर्वा कलुषा बभूवुर्मृगाश्च रौद्रा बहुधा विनेदु समागतास्तत्र तु नागयक्षा महर्षयश्चक्रचराश्च सिद्धा नवः समावृत्य च पक्षिसङ्गा विनेदुरुच्चै परमप्रहृष्टा आयन्तं सरथं दृष्ट्वा तूर्णमिन्द्रध्वजं कपिननाद च महानादं व्यवदच्च वेगवान् इन्द्रजित् सरथं दिव्यमाश्रितश्चित्रकारमुखः धनुर्विस्फारयामास तदिदुर्जितनीश्वरम् ततः समेतावति तीक्ष्णवेगो महाबलो तोरन् निर्विशङ्को कपिश्च रक्षोधिपतिस्तनूजा सुरासुरेन्द्राविबद्धवैरो सतस्य वीरस्य महारथस्य धनुष्मतः संजति सम्मतस्य शरप्रवेगं व्यहनत् प्रवृद्धश्चचार मार्गे पितुरप्रमेय ततः सरानायत तीक्ष्णशल्यान् सुपत्रिणः काञ्चन चित्रपुङ्खान् मुमोच वीरः परवीरहन्ता सुतं ततान् वज्रसमानवेगान् ततः सतत्स्यन्दननिष्वनं च मृदङ्गभेरीपटहस्वनं च विकृष्यमानस्य च कार्मुकस्य निशम्य घोषं पुनरुत्पपात शरानामन्तरिश्वासु व्यावर्तत् महाकपि हरिस्तस्याभिलक्ष्यस्य मोक्ष्यं लक्ष्यसङ्ग्रहं शरानाम् अग्रतस्तस्य पुनः समविवर्तत प्रसार्य हस्तो हनुमानुत्पपाता नीलात्मजा ता उभो वेगसम्पन्नो रन्कर्म विशारदो सर्वभूतमनुग्राही चक्रतुर्युद्धमुत्तमं हनुमतो वेदनराक्षसोऽन्तरं न मारुतिस्तस्य महात्मनोऽन्तरं परस्परं निर्विशो बभूवतु समेत्यतो देवसमानविक्रमौ ततस्तु लक्ष्ये सविहन्यमाने सरिस्वमोघेषु च सम्पतत्सु जगाम चिन्तां हतिं महात्मा समाधिसंयोगसमाहितात्मा ततो मतिं राक्षसराजसूनुश्चकार तस्मिन् हरिवीरमुख्ये अवध्यतां तस्य कपेः समीक्ष्य कथं निगच्छेदिति निग्रहार्थं तथा पैतामहं वीरः स्वस्त्रमस्त्रविदाम्बरा सन्ददेशु महातेजास्तं हरिप्रवरं प्रति अवध्योऽयमिति ज्ञात्वा तमस्त्रेणास्त्रतत्त्ववित् धिजग्राह महाबाहु मारुतात्मजमिन्द्रजित्तेन बद्धस्ततोस्त्रेण राक्षसेन सवानरः अभवन् निर्विचेष्टस्य पपात च महीतले ततोऽथ बुद्ध्वा स तदस्त्रबन्धं प्रभो प्रभावात् विगताल्पवेगः पिता महानुग्रहमात्मनश्च विचिन्तयामास हरिप्रवीर ततः स्वयं भुवैर्मन्त्रेर्ब्रह्मास्त्रं चाभिमन्त्रितं हनुमान् चिन्तयामास वरदानं पितामहात्
नम्यस्य बन्धस्य च शक्तिरस्ति विमुक्षणे लोकगुरो प्रभावात् इत्येवमेवं विहितोऽस्त्रबन्धो मयात्मयोनेरनुवर्तितव्यः सवीर्यमस्त्रस्य कपिर्विचार्य पितामहानुग्रहमात्मनस्य विमोक्षशक्तिं परिचिन्तयित्वा पितामहाज्ञामनुवर्तते स्म अस्त्रेणापि हि बद्धस्य भयं मम न जायते पितामह महेन्द्राभ्यां रक्षितस्यानिलेन च ग्रहणे चापि सक्षोभिर्महान्मय गुणदर्शनं राक्षसेन्द्रेण संवादस्तस्मात् गृह्णन्तु मां परे सनिश्चितार्थः परवीरहन्ता समीक्षकारे विनिवृत्तचेष्टा परे प्रसह्याभिगतिर्निगृह्य ननादतेस्ते परिवर्चमान ततस्ते राक्षसा दृष्ट्वा विनिश्चेष्टमरिन्दमं बबन्धुसनवल्कैश्च द्रुमचीरैश्च संहते सरोचयामास परैश्च बन्धं प्रसह्य वीरैरभिगर्हणं च कौतूहलान् मां यदि राक्षसेन्द्रो द्रष्टुं व्यवस्येदिति निश्चितार्थः सबद्धस्तेन बल्केन विमुक्तोऽस्त्रेण वीर्यवान् अस्त्रबन्धः स चान्यं हि न बन्धमनुवर्तते अथेन्द्रजित्तं द्रुमचीरबद्धं विचार्य वीरः कपिसत्तमं तं विमुक्तमस्त्रेण जगाम चिन्तामन्येन बद्धोऽप्यनुवर्तते स्त्रम् अहो महत्कर्म कृतं निरर्थं न राक्षसैर्मन्त्रगतिर्विमृष्टा पुनश्च नास्त्रे विहितेस्त्रमन्यत्र वर्तते संशयितास्म सर्वे अस्त्रेण हनुमान् मुक्तो नात्मानमवबुध्यते कृष्यमानस्तु रक्षोभिस्तेष्य वन्देर्निपीडितः अन्यमानसतः क्रूरे राक्षसे कालमुष्टिभिः समीपं राक्षसेन्द्रस्य प्राकृष्यत् स वानरः अत्यन्तजित्तं प्रसमीक्ष्य मुक्तमस्त्रेण बद्धं द्रुमचीरसूत्रे व्यदर्शयत् तत्र महाबलं तं हरिप्रवीरं सगनाय राज्ञे तं मत्तमिव मातङ्गं बद्धं कपिवरोत्तमं राक्षसा राक्षसेन्द्राय रावणाय निवेदयन् कोऽयं कस्य कुतो वापि किं कार्यं कोऽभ्युपासय इति राक्षसवीराणां दृष्ट्वा संजग्गिरे कथा अन्यतां दह्यतं वापि भक्षतामिति चापरे राक्षसास्ततः संक्रुद्धा परस्परमथा ब्रुवन् अतीत्यमार्गं सहसा महात्मा सतत रक्षोधिपपादमूले ददर्श राज्ञा परिचारवृद्धान् गृहं महारत्नविभूषितं च स ददर्श महातेजा रावणः कपिशत्तमं रक्षोभिर्विकृताकारे तिष्यमानमितस्ततः राक्षसाधिपतिं वापि ददर्श कपिशत्तमः तेजोबलसमायुक्तं तपन्तमिव भास्करं सरोषसंवर्धिततां दृष्टिर्दशाननस्तं कपिमन्ववेक्ष्य अथोपविष्टान् कुलशीलवृद्धान् समाधिसत्तं प्रतिमुख्यमन्त्रिन् यथाक्रमं तैः स कपिश्च पृष्टः कार्यार्थमर्थस्य च मूलमादौ निवेदयामास हरीश्वरस्य दूतः सकाशादहमागतोऽस्मि इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 44 सर्गः। ओम श्री सीतारामचन्द्रार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तमा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा तत्स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयेत्।